ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगैयुञ्जन्मताशयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानन्देकं सविज्ञानम् इतौ वक्ष्याम्यशेषतः यज्ञात्वानेकभूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः गं मनो बुद्धिरेव च अहङ्कार इत्ययं मे भिन्नाः प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूता महाभागो ययेदन्धार्यते जगत् एतद् योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रस रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु सप्तं के पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चागं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्थर्येवैति तान् विद्धि ये नत्वगन्तेषु ते मयि त्रिभिर्गुणमयैर्भावाः येभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायोमेतान् तरन्ति ते। नमान् दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया प्रवृत्तज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते माम् जनाः सुकृतिनोऽर्जुन। अर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अगं स च मत्प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्ता मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवानां प्रपद्यते वासुदेवः सर्वमिति
समहात्मासु दुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते प्रपद् प्रपद्यन्तेऽन्यदेवताः तं तन्नियममास्थाय प्रकृत्या नियता स्वया यो यो यायान् तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विद तां तामे तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधानिमीगते लभते च ततः कामान् मयैव विहितानि तान् अन्तवन्तु फलं तेषां तत्त्वत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मद्भक्ता यान्ति ममपि अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः मामव्ययमनुत्तमं नागं प्रकाश सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समितीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमूर्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढौ वृताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कतः कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संजितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः ययौ वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च
मय्यर्पिता मनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानु याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अरोणनीयां समनुस्मरेद्यग सर्वस्य धाधारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन्तेगं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्यागं सुलभः पार्थ नित्ययुक्तस्योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति मगात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अगर्ह्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यगरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यगरागमे परस्तस्मातु भावोऽन्यो व्यक्तो व्यक्तास् परस्तस्मातु भावोऽन्यो व्यक्तो व्यक्ताः सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तस्माद् परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यास्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरगः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतीयेते जगतः शाश्वते मते एकया
एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्तु चैव दानेषु यः पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमौ धर्म्यं सुसुखं कर्तुमव्ययम् अक्षरदधानाः पुरुषागा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया तदमिदं सर्वं जगतव्यक्तमूर्तिना मस्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमगान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतियान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पाधौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमगेश्वरम् मोगाशामोगकर्माणः मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोगिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्य भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन
एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अगं क्रतुरहैयज्ञक स्वाद स्वादाहगममौषधम् मन्त्रोऽहमगमे वाज्यम् अग अगमग्निर अगमग्निररम् अगमग्निरगम् अगमग्निरगम्भुतम् पिता पितागमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम् तपाम्यहमहौ वर्षं निगृह्णां युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चागमर्जुन त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा सर्व यज्ञैः यज्ञैरिष्ट्वा सर्व यज्ञैरिष्ट्वा सर्वगतिं प्रार्थयन्ते ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा ते तं भुक्त्वा स्वर्गलोका ते तं भुक् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्यमर्त्यलोकौ विशन्ति एतन्त्रयी धर्ममनुप्र एवन्त्रयी धर्ममनुप्रपन्नाः गता गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योग योगक्षेमौ वगाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्ये विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि न तु मामपि न तु मामपि जानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवौ वृता देवान् पितॄन् यान्ति पितृवृताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपकृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जु यज्जुहोषि यज्जुहोषि ददासि यत् तत्तपस्यासि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेकं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यकम् अपि चेत् सुदुराचारः भजते मामनान्यभाक् साधुरेव स मन्तव्यः सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति
कौन्तेय प्रतिजानीहि न मे न मे भक्तः प्रणश्यति मामी पार्थव्यपाश्रित्य य- य- ये येऽपि स्युः पापयोनयग त्रियो त्रियो वैश्यास्तथा शूद्रागा तेऽपि यान्ति परां गतिम् किं ब्रह्म किं पुनर्ब्रह्मणः पुण्यागा भक्ता राजर्ष भक्ता राजर्षयस्तथा अनित्यमसुकल्लोका अनित्यमसुकल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तागा मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणग ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्य योगनाम नवमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवान् उवाच भूय एव महाभागो शृणु मे परमौ वचः यत्तेकं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरगणागा प्रभवन्न मगर्षयः अगमादिर्देवानं महर्षीणां च सर्वशः ये मामजमनातिं च वेति लोकमगेश्वरम् असम्मूढस्य मर्त्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोगः क्षमा सत्यं शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानै यशो यशः भवन्ति भावभूतानां मत्त एव पृथक्विधाः मगर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषा लोक इमौ प्रजाः एता विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चिन्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति चरमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अगमज्ञानजन्तमग नाशयाम्यात्मभावस्तग ज्ञानदीपेन भारत अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेव भजौ विभुम् आगुस्त्वा वृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मा वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं
एतत्त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक् वक् वक्तुमर्हस्य शेषेण दिव्यायात्मविभूतयग याभिर्विभूतिभिर्लोकान् इमां त्वौ व्याप्य तिष्ठसि कथौ विद्यामगै योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूतकथय दृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्यायात्मविभूतयः प्रायतान्यतत कुरुश्रेष्ठ प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अगमात्मा गुडाकेश सर्वभूताश्रयस्थितः अगमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामगौ विष्णुः ज्योतिषां रविरंशुभान् मरीचिर्मरुतामस्मि नक्षत्राणामगं शशि वेदानां सामवेदोऽस्मि वेदानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामगं पुरोधसाञ्च मुख्यं मां विधि पार्थ बृहस्पतिं सेनानीनामगं स्कन्दक सरसामस्मि सागरग महर्षीणां भृगुरगं गिरामस्म्येकमक्षरं यज्ञानञ्चपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोर्भवम् ऐरावदङ्गजेन्द्राणां नराणां च नराधिपम् आयुधानामगौ वज्रं धेनूनामस्मि कामधृक् प्रजनश्चास्मि गन्धर्वः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामगं पितॄणामर्यमा चास्मि समसंयमतामगं प्रगलादश्चास्मि दैत्यानां कालकलयतामगं मृगाणां च मृगेन्द्रोगं वैनतेयश्च पक्षिणां प्रणवः पवतामस्मि
राम रामशस्त्रमृतामगम् ऐ जशानामकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवागमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामगम् अक्षराणा अक्षरा मृत्युः सर्वहरश्चागम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्यनारीणाम् स्मृतिर्मेधा धृतिः क्षमा भृग भृगः साम तथा साम्नाम् गायत्री छन्दसामगम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं च द्यूतं चलयतामस्मि तेजस्तेजस्विनामगम् जयोऽस्मि जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामगम् ऋषीणा वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहौ व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामगम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न ततस्ति विना यस्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप येष दूतेशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमस्तस्त्वं श्रीमधूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टव्यागमिदं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्चितं सत्त्वयोक्तौ वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ विभूतानां श्रुतौ विस्तरशो मया त्वत्कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत् यथार्थ्यत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि यच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवान् उवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः
शतशोतशगस्त्रशग नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तम् जगत्कृत्स्नम् पश्याद्य सचराचरम् मम देहे गुडाकेश यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तौ विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्याद् भासस्तस्य महात्मनः तत्रैकस्तम् जगत्कृत्स्नम् प्रविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः हृष्टरो मा धनञ्जयः प्रणम्य शिरसा देवम् कृताञ्जलिरभाषस अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तन्न मध्यन्न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तम् दीप्तानलोकाद्युतिमप्रमेयम् त्वमक्षरं परमौ वेदितव्यम् त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तिवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्त हुताशवक्त्रम् स्वतेजसा विश्वमिदन्तपन्तम् द्या वा पृथिव्योरतिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भूतं रूपमुग्रन्थवेदं
त्रयं प्रव्यदितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचित् भीताः प्राजलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्यागा विश्वेश्विनौ मरुदश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गागा वीक्षन्ते त्वा विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुद्रंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथागम् नभस्पृशन् दीप्तमनेकवर्णं याप्ताननं याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिन्न विन्दामि शांश्च विष्णो दृष्ट्वा द्रंष्टा च ते मुकन्ति दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सगैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सगास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति द्रंष्टाकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सदृश्यन्ते चूर्णितैरुत्तमाङ्कैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाम्भिमुखान् द्रवन्ति तथा तवामि नरलोकान् वीरागा विशन्ति वक्त्रण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिग्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपग नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानाभिं तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धग लोकान् समाहर्तुमिह प्रवृद्धग ऋते पीत्वा न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः
तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शूद्रान् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निगताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतान् स्वान् जहिमा व्यतिष्ठागा युद्धस्व जेतासि रणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेशमानं करीटी नमस्कृत्वा भूय एवाग कृष्णं सगद्गदं भीतभीताः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमरेन्महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणग त्वमस्य विश्वस्य परन्निधानम् वेत्तासि वेद्यं च परं च धाम त्वया तव विश्वमनन्तरूपम् वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमोऽस्तु ते सहस्रकृत्वग पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वगा सकेति मत्वा प्रसभयुक्तं ये कृष्ण ये यादव ये सकेति अजानता महिमानं महिना अजानता महिमानन्दवेत्तं मया प्रमादात् प्रणयेन वापि यच्चावगसार्थमसत्कृतोऽसि विगारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामगमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गरुर्गरीयान् न त्वत्समोऽस्त्यप्यधिकः कुतोऽद्यग लोकान् त्रयोऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामगमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च
भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास गरीडिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमगन्ततैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मय्या प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोभयौ विश्वमनन्तमाद्यं जन्मे न द्रष्टुपूर्वम् न न वेद न वेदयज्ञाध्ययनैर्न थानैः न च कीर्याभिर्नतो तपोभिरुप्रैः एवं रूपः शक्यः खलु द्रष्टुं कुरु ब्रवीर मा ते व्यथा मा च विमूढभावग दृष्ट्वा रूपं घोरमिरुमेदं यपेत भीतः प्रीतमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुन वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नागौ वेदैर्न तपसा न दानेन न तेजया शक्य एव विदो द्रष्टुं दृष्टवानसि माव्यथा भक्त्या त्वनन्यया शक्यः अगमेव विदोऽर्जुन जातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमग मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ता तमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम्
वेगवद् वेगवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परागा अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि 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 न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनः आद्यस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अद ऊर्ध्वन्न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामि चाप्तुं धनञ्जय अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्नोषि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाज्ञानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततै योगी यतात्मा दृष्टनिश्चयः मय्यर्पितमनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकान्नो च यः हर्षाभर्षभयोद्वेगैः मुक्तो मुक्तो यः स च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यतः सर्वरम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोगो शीतोषण सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः हेतुधर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमागा मद्भक्तास्तेतीव मे प्रियागा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः हरि ओम् तत्सत्